अथ श्री गजेन्द्रमोक्ष। श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच। ओं नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयं भुवम्। यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविददृक्साक्षभूयं तदीक्षते स आत्ममूलोऽवतमात् परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु चर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनर्को हति गन्तुमीरतुम्। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु। दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृक्षति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिक्षन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्त्ये दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमयेश्वराय। यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम्। एकान्तियो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश अव्यक्तमाध्यात्मिकयोगगम्ययम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः। यथार्चिषो गृहसवितुर्गभस्तयो निर्यान्ति सन्न्यात्सकृतस्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो
बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगे संतं नमोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपिनिर्खिलात्मकत्वा तत्राखिलामरमयो हरिराविराश्रित तं तद्वदार्तामुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयसः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गरुन्मतिहरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयो जहार ग्राह्यादविपाटितमुखादरिडा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणाम् इति श्री गजेन्द्रमोक्षस्तोत्रम्। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो
वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलां मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयं भुवं यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविददृक्साक्षभूयं तदीक्षते स आत्ममूलोऽवतमात् परात्परः कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु चर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनर्को हति गन्तुमीरतुम्
यथा नटस्य कृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृक्षति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिक्षन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजने सुशक्त्ये दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमयेश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तियो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश अव्यक्तमाध्यात्मिकयोगगम्ययम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिषो गृहसवितुर्गभस्तयो निर्यान्ति सन्न्यात्सकृतस्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्मन् सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगे संतं नमोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकदेव उवाच
एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपिनिर्खिलात्मकत्वा तत्राखिलामरमयो हरिराविराशित तं तद्वदार्तामुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयसः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गरुन्मतिहरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपयो जहार ग्राह्यादविपाटितमुखादरिडा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणाम् इति श्री गजेन्द्रमोक्षस्तोत्रम्। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते
वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्रीगणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं। मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम्। अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकं। चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं। गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं। मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं। यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं। सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं। गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गजेन्द्रमोक्ष। श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयं भुवं। यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविददृक्साक्षभूयं तदीक्षते स आत्ममूलोऽवतमात् परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु चर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनर्को हति गन्तुमीरतुम्। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु। दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालं रक्षति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे
पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिक्षन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजने सुशक्त्ये दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमयेश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम्। एकान्तियो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश अव्यक्तमाध्यात्मिकयोगगम्ययम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिषो गृहसवितुर्गभस्तयो निर्यान्ति सन्न्यात्सकृतस्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगे संतं नमोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपि निर्खिलात्मकत्वा तत्राखिलामरमयो हरिराविराश्रित तं तद्वदार्तामुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयसः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गरुन्मतिहरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयो जहार ग्राह्यादविपाटितमुखादरिडा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणाम् इति श्री गजेन्द्रमोक्षस्तोत्रम्। अथ श्री आदित्यकवचम्।
श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रीकृणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं
मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकम् यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकम् सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकम् गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत् इति श्री गणनायकाष्टकम्। अथ श्री गजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयं भुवम् यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविददृक्साक्षभूयं तदीक्षते स आत्ममूलोऽवतमात् परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु चर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनर्को हति गन्तुमीरतुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृक्षति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिक्षन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्त्ये दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमयेश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति
किं त्वाशिशोरात्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तियो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश अव्यक्तमाध्यात्मिकयोगगम्ययम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिषो गृहसवितुर्गभस्तयो निर्यान्ति सन्न्यात्सकृतस्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगे संतं नमोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपि निर्खिलात्मकत्वा तत्राखिलामरमयो हरिराविराश्रित तं तद्वदार्तामुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयसः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गरुन्मतिहरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयो जहार ग्राह्यादविपाटितमुखादरिडा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणाम् इति श्री गजेन्द्रमोक्षस्तोत्रम्। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः
स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापै प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुकलामौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्। अथ श्री गजेन्द्रमोक्ष। श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच
ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयं भुवम् यः स्वात्मनिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविददृक्साक्षभूयं तदीक्षते स आत्ममूलोऽवतमात् परात्परः कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु चर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनर्को हति गन्तुमीरतुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृक्षति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिक्षन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते वृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्त्ये दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमयेश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशोरात्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तियो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश अव्यक्तमाध्यात्मिकयोगगम्ययम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिषो गृहसवितुर्गभस्तयो निर्यान्ति सन्न्यात्सकृतस्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्मन् सन् न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या
इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगे संतं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कतीन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानः नैते यदोपससृपिनिर्खिलात्मकत्वा तत्राखिलामरमयो हरिराविराश्रित तं तद्वदार्तामुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयसः संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽव्यगमदासु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गरुन्मतिहरिं ख उपात चक्रम् उच्छिप्य साम्बुजकरं गिरिमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयो जहार ग्राह्यादविपाटितमुखादरिडा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणाम् इति श्री गजेन्द्रमोक्षस्तोत्रम्। अथ श्री आदित्यकवचम्। श्रीगणेशाय नमः। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणीरिति बीजं सूर्य इति शक्तिः आदित्य इति कीलकं श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरैः सदा वन्द्यं ग्रहैश्च परिवेष्टितं ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः आर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु श्रिक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्तण्डो गलं पातु त्विषाम्पतिः पादो वृन्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते आयातयामं तं किञ्चित् द्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सह योत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च
ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगाति सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्न सूर्यलोकमवाप्नुयात्। अथ श्री गणनायकाष्टकम्। एकदन्तं महाकायं तप्तकाञ्चनसन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकं मौञ्जीकृष्णाजिनधरं नागयज्ञोपवीतिनं बालेन्दुशुक्लां मौलिं वन्देऽहं गणनायकम् अम्बिकाहृदयानन्दं मातृभिः परिवेष्टितं भक्तप्रियं मदोन्मन्तं वन्देऽहं गणनायकं चित्ररत्नविचित्राङ्गं चित्रमालाविभूषितं चित्ररूपधरं देवं वन्देऽहं गणनायकं गजवक्त्रं सुरश्रेष्ठं कर्णचामरभूषितं पाशाङ्कुशधरं देवं वन्देऽहं गणनायकं मूषकोत्तममारुह्यं देवासुरमहाहवे योद्धुकामं महावीर्यं वन्देऽहं गणनायकं यक्षकिन्नरगन्धर्व सिद्धविद्याधरः सदा स्तूयमानं महाबाहुं वन्देऽहं गणनायकं सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्देऽहं गणनायकं गणाष्टकमिदं पुण्यं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि विद्यावान् धनवान् भवेत्। इति श्री गणनायकाष्टकम्।